गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते द्वादश स्कन्धे अथ अष्टमो अध्यायः। श्री शौनक उवाच। सूतजीवचिरं साधो वदनो वदताम्बर तमस्य पारे भ्रमतां नृणां त्वं पारदर्शनः। आहुश्चिरायुषं ऋषिं मृकण्डतनयं जनाः यः कल्पान्ते उर्वरितो येन ग्रस्तमिदं जगत् स वा अस्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गववृषः। स वा अस्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गववृषभः। नैवाधुनापि भूतानां सम्प्लवः कोऽपि जायते एक एवार्णवे भ्राम्यन् ददर्श पुरुषं किल बटपत्रपुटे तोकं शयानं त्वेकमद्भुतम्। एष नः संशयो भूयान् सूतकौतूहलं यतः तं नश्छिन्धि महायोगिन् पुराणेष्वपि सम्मतः। श्री सूत उवाच। प्रश्नस्त्वया महर्षेयं कृतो लोकभ्रमापहः नारायणकथा यत्र गीता कलिमलापः। प्राप्तद्विजातिसंस्कारो मार्कण्डेयः पितुः क्रमात् छन्दांसधीत्य धर्मेण तपः स्वाध्यायसंयुतः। बृहद्व्रतधरः शान्तो जटिलो वल्कलाम्बरः बिभ्रतकमण्डलुं दण्डम् उपवीतं समेखलं कृष्णाजिनं साक्ष्यसूत्रं कुशाश्चानियमर्धये अग्न्यर्कगुरुविप्रात्म स्वरचयन् सन्ध्ययोर्हर्विं सायं प्रातः स गुरुवे भैक्ष्यमाहृत्य भाग्यतः। बुभुजे गुर्वनुज्ञातः शक्रन्नो चेदुपोषितः एवं तपः स्वाध्याय अपरो वर्षाणां युतायुतम् आराधयन् हृषीकेशं जिज्ञे मृत्युं सुदुर्जयं। ब्रह्मा भृगुर्भवो दक्षो ब्रह्मपुत्राश्रये परे नृदेव पितृभूतानि तेनासन्नतिविस्मिताः। इत्थं बृहद्व्रतधरस् तपः स्वाध्याय संयमैः दध्यावदोक्षजं योगी ध्वस्तक्लेशान्तरात्मना तस्यैवं युञ्जितश्चित्तं महायोगेन योगिनः व्यतीयाय महान् कालो मन्वन्तरषडात्मकः। एतत् पुरन्दरो ज्ञात्वा सप्तमेऽस्मिन् किलान्तरे तपो विशङ्कितो ब्रह्मन् नरेभे तद्विघातनम्। गन्धर्वाप्सरसः कामं वसन्तमलयानिलो मुनये प्रेषयामास रजस्तोकमदौ तथा। ते वै तदाश्रमं जगमुर्हिमाद्रेः पार्श्व उत्तरे पुष्पभद्रा नदी यत्र चित्राख्या च शिला विभो। तदाश्रमपदं पुण्यं पुण्यद्रुमलताञ्चितं पुण्यद्विजकुलाकीर्णं पुण्यामलजलाशयम्। मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितं मत्तवर्हिनिटाटोपं मत्तद्विजकुलाकुलं। वायुः प्रविष्ट आदाय हिमनिर्झरशिखरान् सुमनोभिः परिष्वक्तो बभावुत्तम्भयन् स्मरन्।
स्मरम् उद्यच्चन्द्रनिशावक्त्रः प्रवालस्तु बकालिभिः गोपद्रुमलताजालैस्तत्रासीत् कुसुमाकरः अन्वीयमानो गन्धर्वैर्गीतवादित्रयूथकैः अदृश्यत्तात् चापेषु श्वः स्त्रीयूथपतिः स्मरः हुत्वाग्निं समुपासीनं दद्रशुः शक्रकिङ्कराः मीलिताक्षं दुराधर्षं मूर्तिमन्तमिवानलं ननृतुस्तस्य पुरतः स्त्रियोऽथो गायका जगुः मदङ्गवीणापणवैर्वाद्यं चक्रुर्मनोरमम् सन्दधेस्त्रं स्वधनुषि कामः पञ्चमुखं तदा मधुर्मनोरजस्तोक इन्द्रभृत्या व्यकम्पयन् क्रीडन्त्याः पुञ्जिकस्थल्याः कन्दुकैः स्तनगौरवात् वृषमुद्विग्नमध्यायाः केशविश्रंसितसृजः इतस्ततो भ्रमद्दृष्टेश्चलन्त्या अनुकन्दुकं वायुर्जहार तद्वाशः सूक्ष्मं त्रुटितं मेखलं विससर्ज तदा बाणं मत्वा तं स्वजितं स्मरः सर्वं तत्राभवन्मोघां निशस्य अनीशस्य यथोद्यमः त इत्थमपकुर्वन्तो मुनेस्तत्तेजसा मुने दह्यमानानि वव्रतुः प्रबोध्याहिमिवार्भकाः इतीन्द्रानुचरैर्ब्रह्मन् दर्शितोऽपि महामुनिः यन्नागादहमो भावं न तच्चित्रं महत्सु हि दृष्ट्वा निस्तेजसं कामं सगणं भगवान् स्वराट् श्रुत्वानुभावं ब्रह्मर्षेर्विस्मयं समगात्परम् तस्यैवं युञ्जतश्चित्तं तपः स्वाध्यायसंयमैः अनुग्रहायाविरासीन् नरनारायणो हरिः तौ शुक्लकृष्णौ नवकञ्जलोचनौ चतुर्भुजौ रौरववल्कलाम्बरौ पवित्रपाणि उपवीतकं त्रिव्रत कमण्डलुं दण्डमृजुं च वेणुवं पद्माक्षमालामुत्जन्तुमार्जनं वेदं च साक्षात् तप एव रूपिणौ तपत्तडिर्द वर्णपिशङ्गरोचिषा प्रांशु दधानौ विबुधर्षभार्चितौ ते वै भगवतो रूपे नरनारायणावृषि द्रष्टवोत्थायादरेणोच्चैर्ननामाङ्गेन दण्डवत् सतत सन्दर्शनानन्द निर्वृतात्म इन्द्रियाशयः हृष्टरोमाश्रुपूर्णाक्षो न सेहे तावुदीक्षितुम् उत्थाय प्राञ्जलिः प्रहुव औत्सुक्यादाश्लिषन्निव नमो नम इति सानो बभाषे गद्गदाक्षरः तयोरासनमादाय पादयोर्वनिज्य च अर्हणेनानुलेपेन धूपमाल्यैर्पूजयत् सुखमासनमासीनौ प्रसादाभिमुखौ मुनि पुराणं मे पादाभ्यां गरिष्ठाविदमब्रवीत्। श्री मार्कण्डेय उवाच किं वर्णयेतौ विभो यदुदीरितोषुः संस्पन्दते तमनुवाङ् इन्द्रियाणि स्पन्दन्ति वै तनुभृताम् अजस्व स्पन्दन्ति वै तनुभृतां जसर्वयोश्च
स्वास्याप्यथापि भजताम् असि भावबन्धुः मूर्ति इमे भगवतो भगवंस्त्रिलोक्याः क्षेमाय तापविरमाय च मृत्युजित्यै नानाविभर्षवितुमन्ये तनुर्यथेदं सृष्ट्वा पुनर्ग्रससि सर्वमिवोर्णनाभिः तस्यावितुः स्थिरचरे शितुरङ्घ्रिमूलं यत्स्थं न कर्मगुणकाल रुजः स्पृशन्ति यद् वै स्तुवन्ति निनमन्ति यजन्त्यभीक्ष्णं ध्यायन्ति वेदहृदया मुनयस्तदाप्त्यै नान्यं तवाङ्घ्र्युपनयादपवर्गमूर्तेः क्षेमं जनस्य परितोभिः ईश विद्मः ब्रह्माभिवेद्यल्मतो द्विपरार्धधिष्ण्यः कालस्य ते किमुत तत्कृतभौतिकानां तद्वै भजाम्यरितधियस्तव पादमूलं हित्वेदमात्मच्छदि चात्मगुरोः परस्य देहाद्यपार्थं सदन्त्यम् अभिज्ञमात्रं विन्देत ते तर्हि सर्वम् अनिशितार्थं सत्त्वं रजस्तम् इतीश तवात्मबन्धो मायामयाः स्थितिलयोदये हेतवोऽस्य लीलाधृता यदपि सत्त्वमयि प्रशान्त्यै नान्ये नृणां व्यसनमोहभिश्चयाभ्याम् तस्मात्तवेह भगवन्नथ तावकानां शुक्लां तनुं स्वदयितां कुशला भजन्ते यत् सात्वताः पुरुषरूपं मुशन्ति सत्त्वं लोको यतो भयमुतात्मसुखं न चान्यत् तस्मै नमो भगवते पुरुषाय भूम्ने विश्वाय विश्वगुरुवे परदेवतायै नारायणाय ऋषये च नरोत्तमाय हंसाय संयतगिरे निगमेश्वराय यं वै न वेदविदिताक्षपथैर्भ्रमद्भिः सन्तं स्वखेष्वशुषु हृद्यपि दृक्पथेषु तन्मायया आवृतमतिः स एव साक्षात् आद्यस्तवाखिलगुरोरूप साध्यवेदम् यद्दर्शनं निगम आत्मराहः प्रकाशं मुह्यन्ति यत्र कवयोज परायतन्तः तं सर्ववादविषयप्रतिरूपशीलं वन्दे महापुरुषम् आत्मनिगूढबोधम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे 8मो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 9मो अध्यायः। श्री सूत उवाच संस्तुतो भगवानित्थं मार्कण्डेयेन धीमता नारायणो नरसखः प्रीत आह भृगुद्वहं। श्री भगवान उवाच भो भो ब्रह्मर्षि वरयासि भो भो ब्रह्मर्षि वरयासि सिद्ध आत्मसमाधिना मयि भक्त्यान्पायिन्या तपः स्वाध्याय संयमैः वयं ते परितुष्टाः स्म त्वद्बृहद्व्रतचर्यया वरं प्रतीच्छ भद्रं ते वरदेशादभीप्सितम्। श्री ऋषिरोवाच
जितं ते देवदेवेश प्रपन्नार्तिहराच्युत वरेणैतावतालं नो यद्भवान् संदृश्यत गृहीत्वा जादयो यस्य श्रीमत्पादाब्जदर्शनं मनसा योगपक्वेन स भवान् मेक्षगोचरः अथाप्यम्बुजपत्राक्ष पुण्यश्लोकशिखामणे द्रक्ष्ये मायां यया लोकः सपालो वेदशद्भिदां। श्री सूत उवाच। इतीडितो अर्चितः काममृषिणा भगवान् मुने तथेति स स्मयन् प्रागात् वदर्याश्रमीश्वरः तमेव चिन्तयन्नर्थं ऋषिः स्वाश्रम एव सः वसन्नग्न्यर्कसोमाम्बो भूवायुवियदात्मशो ध्यायन् सर्वत्र च हरिं भावद्रव्यैर्पूजयत् क्वचित् पूजां विसस्मार प्रेम प्रसर संप्लुतः तस्यैकदा भृगुश्रेष्ठ पुष्पभद्रा तटे मुनेः उपासीनस्य सन्ध्यायां ब्रह्मन् वायुर्भून्महान् तं चण्डशब्दं समुदीरयन्तं बलाः का भवन् करालाः तं चण्डशब्दं समुदीरयन्तं बलाः का भवन् करालाः अक्षस्थविष्ठामुवचुस्तडिद्भिः श्वनन्त उच्चैरभिवर्षधाराः ततो व्यदृश्यन्त चतुः समुद्राः समन्ततः क्ष्मातल्माग्रसन्तः समीरवेगोर्मिभिरुग्रनक्र महाभयावर्त गभीरघोषाः अन्तर्बहिश्चाद्भिर्तिद्युद्भिः खरैः सतहृदाभिरूपतापितं जगत् चतुर्विधं वीक्ष्य सहात्मना मुनिः जलाप्लुतां क्ष्मां विमनाः समत्रशत् तस्यैव मुद्वीक्षत ऊर्मिभीषणः प्रभञ्जनाघूर्णितवार्महार्णवः आपूर्यमाणो वर्षद्भिरम्बुदैः क्षमामप्यधाद्वीपवर्षाद्रिभिः समम् सक्षमान्तरिक्षं सदिवं सभागणं त्रैलोक्यमासीत् सहदिग्भिराप्लुतं स एक एवोर्वरितो महामुनिर्बभ्राम विक्षिप्य जटा जडान्धवत् क्षुत्रटपरितो मकरैस्तिमिङ्गलैरुपद्रुतो विचिन्भस्वता हतः तमस्य पारे पतितो भ्रमन् दिशो न वेद खंगाम च परिश्रमेशितः क्वचिद् गतो महावर्तैस्तरलैस्ताडितः क्वचित् यादोभिर्भक्ष्यते क्वापि स्वयमन्योन्यघातिभिः क्वचिच्छोकं क्वचिन्मोहं क्वचिद्दुःखं सुखं भयं क्वचिन्मृत्युं वाप्नोति व्याध्यादिभिरुतार्दितः अयुतायुतवर्षाणां सहस्राणि शतानि च व्यतीयुर्भ्रमतस्तस्मिन् विष्णुमायाव्रतात्मनः स कदाचित् भ्रमस्तस्मिन् पृथिव्याः ककुदिद्विजः न्यग्रोधपोतं दद्रशे फलपल्लवशोभितं प्रागुत्तरस्यां शाखायां तस्यापि ददृशे शिशुं शयानं पर्णपुटके ग्रसन्तं प्रभया तमः महामरकतश्यामं श्रीमद्वदनपङ्कजं कम्बुग्रीवं महोरश्कं सुनासं सुन्दरभ्रुवं श्वासैजद्लकाभातं
कम्बुश्रीकर्णदाडिमं विद्रुमाधरभाषेशच्छोडायुतसुधास्मितं पद्मगर्भारुणापाङ्गं हृद्यहासावलोकनं श्वासैर्जलद्बलिसंविघ्न निम्ननाभिदलोदरं चार्वङ्गुलिभ्यां पाणिभ्याम् उन्नीय चरणाम्बुजं मुखे निधाय विप्रेन्द्रो धयन्तं वीक्ष्य विस्मितः तद्दर्शनाद्भीतपरिश्रमो मुदा प्रोत्फुल्लहृत्पद्मविलोचनाम्बुजः प्रहृष्टरोमाद्भुतभावशङ्कितः प्रष्टुं पुरस्तं प्रससार बालकं तावच्छिशोर्वैश्वसितेन भार्गवः सोऽन्तः शरीरं मशको यथा विशत् तत्राप्यदोन्यस्तं चष्टकृतश्नो यथा पुरा मुह्यदतीव विस्मितः खं रोदसी भगणानद्रिसागरान् द्वीपान् सवर्षान् ककुवः सुरासुरान् वनानि देशान् सरितः पुराकरान् खेटान् व्रजानाश्रम वर्णवृत्तयः महान्ति भूतान्यथ भौतिकान्यसौ कालं च नानायुगकल्पकल्पनम् यत्किञ्चिदन्यद्व्यवहारकारणं ददर्श विश्वं सदिवावभासितम् हिमालयं पुष्पवाहां च तां नदीं निजाश्रमं तत्र ऋषि न पश्यत् विश्वं विपश्यन् क्षौषिताञ्चिशोर्वै बहिर्निरस्तोऽन्यपतल्ययाब्धौ तस्मिन् पृथिव्याः ककुदि प्ररूढं वटं च तत्पर्णपुटे शयानं तोकं च तत्प्रेम सुधास्मितेन निरीक्षितोपाङ्गनिरीक्षणेन अथं तं बालकं वीक्ष्य नेत्राभ्यामधिष्ठितं हृदि अभ्ययादतिसङ्क्लिष्टः परिष्वक्तुमधोक्षजम् तावत् स भगवान् साक्षात् योगाधीशो गुहाशयः अन्तर्दधर्षे सद्यो यथेहानिषु निर्मिता तमन्वत् वटो ब्रह्मन् सलिलं लोकसम्प्लवः तिरोधाय क्षणादस्य स्वाश्रमे पूर्ववत् स्थितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे मायादर्शनं नाम 9मो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।